सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कौशिकः नाम द्विजः पूर्वं प्रतिष्ठानपुरे निवसति स्म। तस्य भार्या पातिव्रत्यधारिणी सद्गुणसम्पन्ना च आसीत्। कौशिकः तु जन्मान्तरे कृतस्य पापकृत्यस्य कारणतः अपरिहार्येण कुष्ठरोगेण पीडितः आसीत्। एवं तस्य दुर्दशायां सत्याम् अपि तदीया भार्या सुदती पतिदेवस्य शुश्रूषां महत्या श्रद्धया एव कुर्वती आसीत्। कुष्ठव्रणावृतः सः पादचालनम् अपि कर्तुम् असमर्थः आसीत्। एकदा पत्युः मनोवाञ्छाम् अनुसृत्य सुदती तं स्कन्दस्य उपरि समारोप्य तन्निदेशानुसारं रात्रौ नयति स्म। तदा शूलारोपणाय नीयमानः कश्चन पथी प्राप्तः। मृत्युदण्डं गमितस्य कस्यचित् चोरस्य अन्वेषणं कुर्वन्तः निर्गताः आसन् राजभटाः। परं चोरः माण्डव्यमुनेः आश्रमे उपगूहितः आसीत्। आश्रमे तपः समाचरन् समाधिसुखावस्थितं माण्डव्यम् एव चोरं मन्यमानाः राजभटाः तम् एव शूलम् आरोपयितुं प्रमादवशात् समानीतवन्तः आसन्। सुदती भर्तारं कौशिकं स्कन्दस्य उपरि आरोप्य यदा आगच्छन्ती आसीत् तदा कौशिकस्य पादेन माण्डव्य ऋषिः स्पृष्टः अभवत्। कुत्रापि भटैः क्रियमाणं नयनं दृष्ट्वा आदौ एव क्रुद्धः आसीत् सः मुनिः। इदानीं कौशिकस्य पादस्पर्शात् तु तदीयः क्रोधः पराकाष्ठम् एव गतः अभवत्। सः झटिति अशपत्, भोः, मां पादेन स्पृष्टवान् भवान् सूर्योदयात् पूर्वम् एव पञ्चत्वम् आप्नोतु इति। एतं शापं श्रुत्वा सुदती भयविह्वला अभवत्। न पत्युः परदैवतम् इति मन्यमाना सा यद्यहं मद्भर्तरि पूर्णतया दृढं श्रद्धान्विता स्याम् तर्हि देवा सूर्यनारायण भवान् उदितः एव मा भवतु इति उच्चैः अवदत्। माण्डव्यशापवशात् तु सपदि एव पञ्चत्वं प्राप्नोत् कौशिकः। सुदत्याः शापेन ग्रस्तः सूर्यदेवः तु उदयं प्राप्तुम् एव अशक्तः अभवत्। तदा तु प्रकृतिरपि निस्तेजस्का सञ्जाता। जनानां नित्यकर्माणि अपि स्तब्धानि अभवन्। हव्यस्वीकारे देवगणाः अयोग्याः समभवन्। एतस्य परिहारम् अन्विषन्तः दौर्भाग्यपीडिताः सुरोत्तमाः पातिव्रत्यमुकुटभूताम् अनुसूयादेवीं सम्प्राप्य सर्वं वृत्तान्तम् आमूलाग्रं विनिवेद्य सूर्योदयं कारयतु कृपया इति तां प्रार्थितवन्तः। अत्रिभार्या एतत् अङ्गीकृत्य कौशिकगृहम् अगच्छत्। तां सुदती विनयपूर्वकं स्वागतीकृतवती। सूर्यस्य शापग्रहणवशात् लोके दृश्यमानां दुर्दशां तां विनिवेद्य अनुसूया उक्तवती, यदि भवती सूर्योदयं कारयितुं समर्था भविष्यति तर्हि अवश्यमेव भवत्याः पतिदेवम् अहं पुनर्जीवितं करिष्ये इति। एतत् श्रुत्वा सुदती आत्मना प्रदत्तं शापं प्रतिस्वीकृतवती। तस्मात् पुनरपि पूर्वदिगन्ते सूर्योदयः जनैः अभिदृष्टः। तदा तु अत्रिभार्या अनुसूयादेवी, यदा मया पतिशुश्रूषा अनन्यश्रद्धया क्रियमाणा स्यात् तर्हि कौशिकदेवः पुनर्जीवितः भूत्वा अखण्डं स्वास्थ्यमुखम् अनुभवतु इति अभणत्।
तस्याः अनसूयादेव्याः पातिव्रत्यतपः प्रभावेण कौशिकः पुनर्जीवितः अभवत्, आदर्शपूर्णं सुखमयं जीवनम् अयापयत् च। सुदत्याः शापवशात् उदयं प्राप्तुम् असमर्थं दिवाकरं पुनरपि अनुदिनम् उदयशालिनं कृतवत्याः अत्रिभार्यायाः अनसूयादेव्याः मस्तकस्य उपरि पुष्पवृष्टिं प्रोत्कीर्य तां च स्तुतवन्तः इन्द्रादिदिक्पालकाः अवदन्, अयि पावनगात्रे, अशेषस्य विश्वस्य एव समुद्धरणं कृतवत्या भवत्या अद्वितीयोपेतं जगन्मातृत्वं लोकानां पुरतः शोभावहम् उपस्थापितम्। लोकमोहनकारिणी त्वं त्रिमूर्तिजननीत्वसौभाग्यत्वेन अपि समलङ्कृता भवा इति।